विद्वान् देवस्य हेडो वयासि दिष्टाः यजिष्ठो वैनितमाशोषुजानो विश्वाद्वेषांसि प्रममुभ्यस्मत् स्वाहा इदमग्निवर्णाभ्याम् ॐ सत्तन्नो अग्ने ओमो भवति नेदिष्ठो अस्याौषधो युष्टौ आवयक्ष्मनो वरुणं दराणो विहिवृणीकं सोमो नयेति स्वाहा इदमग्निवर्णाभ्यामिदन्नमः ॐ इमं मे वरुणश्रुधियमद्या च प्रणया त्वामवस्युराधके स्वाहा इदं वरुणाय इदन्नमः ॐ तत्त्वायामि ब्रह्मणा वन्दमानः सदा शास्त्रे जमानो अविर्भिः अहेलमानो वरुणे हवोधुषं समान आयुप्रमोषे स्वाहा इदं वरुणाय इदन्नमः ॐ ये ते शतं वरुणये सहस्रं यज्ञाः वाचा विततामातः तेभिर्नो अद्य सवितोत विष्णुर्विश्वे मुञ्चन्तु मरुता सक्राः स्वाहा इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो वरुभ्यः स्वर्गेभ्य इदन्नमः ॐ मया शाग्ने अस्य न विशस्ति वाश सत्यमि त्वमयासि अयानो यज्ञं वास्य आनो देहि भेषजं स्वाहा इदमग्नये अयसे इदन्नमः ॐ वदुत्तमं वरुणपाशमस्मदवधमं विमध्यमं श्रद्धाय अथा वयमादित्यव्रते तवानागसोदितये स्याम स्वाहा इदं वरुणायादित्याय